ओम मन्त्रम् नमः। पठामः। ओम भूतमङ्गलम् मुनित्रयं नमस्कृत्य स्तुतिः दुःखैश्वर्यभाभ्यः प्रभाव्य च वैयाकरणं सिद्धान्तं वैयाकरणसिद्धान्तकौमुदीं विरुच्यते। एवञ्च गतदिवसे अस्मभिः नभ्रान्नपान्नवेदानासत्यानुचिनकुल नखनपुंसकनक्र नक्षत्रनक्र नाकेषु प्रभृत्या इति सूत्रं पठितम्। अधुना अग्रिमं सूत्रं द्रष्टव्यमस्ति। अग्रे सूत्रं वर्तते। कश्चन अतिरिक्तः शब्दः श्रूयते। अग्रिमं सूत्रं वर्तते। नगो प्राणिष्वन्यतरस्याम् भवतः इयरफोन वा न ज्ञायते, किञ्चित् स्पर्शः जायमानः अस्ति। इयरफोन् इदानीं न स्थापयामि। न स्थापयति चेत् तर्हि तस्य स्पीकर् स्पर्शः अन्यत्र न भवेत् किमपि। अधुना सम्यक् अस्ति, अधुना न श्रूयते किमपि। अस्तु, इदानीं तत्रैव अस्ति, षष्ठाध्याये एव अस्ति। ग्रन्थकारः तत्र नभ्रान्नपान्नवेदानासत्य इत्यादि सूत्रानन्तरम् एकं सूत्रम् एकादिश्चैकस्य चादुकु इति। ततः अग्रिमं सूत्रम् अस्ति नगो प्राणिष्वन्यतरस्याम्, तत्पठति। तत्र नगः इति प्रथमान्तं भवति। अप्राणिषु, न प्राणिषु अप्राणिषु, अथवा न प्राणिनः अप्राणिनः तेषु, अप्राणिषु अन्यतरस्याम् इति तृतीयं पदम् आहत्य त्रिपदम् इदं सूत्रं भवति। तत्र नभ्रान्नपान्न इत्यादि सूत्रात् प्रकृत्या इति अनुवर्तते। नलोपोनयः इत्यतः नयः इत्यनुवर्तते। अलूत्तरपदे इत्यतः उत्तरपदे इत्यधिकारः वर्तते। तत्र नाम तस्मिन् अधिकारे इदं पठितम् इत्यर्थः। तत्र उदाह्रियते किं नग सूत्रार्थः उच्यते। नग इत्यत्र नै प्रकृत्या वा इति। नगः, नगः इति कश्चन शब्दः। तत्र यः नै सः प्रकृत्या तिष्ठति। अन्यतरस्यां नाम विकल्पेन तिष्ठति। तदा नगाः इत्यत्र नलोपोनयः इत्यनेन नलोपः प्राप्तः उत्तरपदे परतः। गच्छति इति गः, नगः नगः। तर्हि नलोपोनयः इत्यनेन तत्र नकारलोपः प्राप्तः, परन्तु एतेन सूत्रेण तस्य विकल्पेन निषेधः क्रियते। नलोपस्य निषेधः क्रियते, अर्थात् नकारः तथैव तिष्ठति। अतः नगाः इति अपि भवति, अगाः इत्यपि भवति। पक्षे नलोपः भवति, अतः अगाः इत्यपि भवति। नगाः अगाः पर्वताः, पर्वताः नगाः भवन्ति अथवा अगाः भवन्ति, न गच्छन्ति, स्थिरतया तिष्ठन्ति एकत्रैव, ते नगाः भवन्ति इत्यर्थः। अप्राणिषु इति किम्? अप्राणिषु इति कुतः उच्यते? तत्र पर्वतः न प्राणवान्, अतः यः न प्राणवान् तस्य एव नयः नकारस्य लोप अथवा प्रकृतिभावः
प्रकृत्या स्युः प्रकृतिभावः विकल्पेन भविष्यति। ओम। यस्मिंस्तु प्राणाः वर्तन्ते तत्र तु प्रकृतिभावप्रसङ्ग एव न, तत्र तु न लोपः भविष्यत्येव, यथा अगः वृषलः शीतेन इत्यस्ति अग्रमे। वृषलः प्राणिवाचकः एवं किल। नाम तत्र शीतकारणेन न चलति, यस्य चलने शीतं कारणं भवति, कारणीभूतं भवति, सः वृषलः। शीतेन अगः, नाम शीतम् अस्ति इति कारणात् एषः वृषलः अगः अस्ति, नाम न चलति इत्यर्थः, न गच्छति इत्यर्थः। वृषलः तत्र जातिविशेषवाचकः शब्दः वर्तते। वृषलो नाम शूद्रः अथवा वर्ण विशेषवाचकस्य पर्यायः। तर्हि सः अगः अस्ति, तस्य प्राणित्वं भवति। प्राणित्वात् तत्र नयः प्रकृतिभावः विकल्पेन न प्रवर्तते, अपि तु नयलोपः एव भवति। केन? न लोपो नयः, अतः अगः इति भवति इत्यर्थः। अतः एव अप्राणिषु इत्युच्यते। यदि तु अप्राणिषु इति नोच्येत तर्हि तु सूत्रं नगोऽन्यतरस्याम् इति स्यात्। तर्हि तत्र प्राणिनः वा भवन्तु अथवा अप्राणिनो वा भवन्तु, सर्वत्रापि नयः विकल्पेन प्रकृतिभावः भवति। तथा चेत् नगो वृषलः शीतेन इत्यपि स्यात्, तत्तु नापेक्षितम्, अनिष्टम्। अतः प्रकृते एतेन सूत्रेण तत्र व्यवस्था ज्ञातव्या। एतावान् विषयः अस्मिन् सूत्रे वर्तते। मन्ये सरलत्वात् स्पष्ट एव। इदमपि सुगममेव इति कृत्वा व्याख्यात्रा न व्याख्यातं न किमप्यत्र उक्तम्। अग्रे कथयति ग्रन्थकारः, व्याख्यातत्र स्म एतद् इंगितं करोति। किम्? अनुवर्तमान इति किं कथयति? मूले पश्य। नित्यं क्रीडा जीविकयोः इत्यतः नित्यम् इत्यनुवर्तमाने द्वितीयाध्यायस्य द्वितीयपादे प्रविष्टः अस्ति। इतः पूर्वं यः पठितः नै, सः तु द्वितीयाध्यायस्य द्वितीयपादस्य षष्ठं सूत्रम्। ततः अग्रे कानिचन सूत्राणि पूर्वं पठितानि सन्ति। नित्यं क्रीडाजीविकयोः इत्यपि सूत्रं पठितं वर्तते। तस्य उद्दालपुष्पभञ्जिका इति क्रीडायां तत्पुरुषस्य उदाहरणम्। आजीविका अर्थे तत्र दन्तलेखकः इति उदाहरणद्वयम् अस्माभिः पठितमासीत् इति स्मरेत् भवान् इति अहं चिन्तयामि। सद्यः न स्मर्यते इति पश्चात् पश्यतु। भवतु। तर्हि तत्र नित्यम् इति पठितं, ततः नित्यम् इति अनुवर्तते ततः अग्रिमेषु सूत्रेषु इत्यर्थः। नित्यमिति अनुवर्तनं नाम समासविधयः वक्ष्यन्ते इति शेषः। नाम नित्यं क्रीडाजीविकयोः इत्यतः नित्यम् इत्यनुवर्तमाने समासविधयः वक्ष्यन्ते। केचन अन्येपि विशिष्टाः तत्पुरुषभेदाः तत्पुरुषसमासभेदाः वक्ष्यन्ते इत्यर्थः। के ते विधयः इत्येतत् तत्र पठति आद्यं विधिम्।
कुगतिप्रादयः कुगतिप्रादयः इत्यस्ति। अष्टादशं सूत्रं भवति द्वितीयपादस्य। तत्र कथं विग्रहः कर्तव्यः चेत् उश्च गतिश्च प्रादयश्च किल। गतिप्रादयः तावदेव प्रथमविभक्तेः बहुवचनम् अस्ति। प्र आदिः येषान्ते प्रादयः ते के इति वयं सम्यक् जानीमः न वा? कः सूत्रार्थः चेत् सूत्रार्थस्तु अवलोकयिष्यते। ततः पूर्वं व्याख्यात्रा किमपि उक्तं समस्यन्ते इति सः तत्पुरुषः इत्यभिज्ञेयम्। आमां नाम इतः परं वक्ष्यन्ते एते सः तत्पुरुषः भवति। इतः प्राक्तनमेव सूत्रं वर्तते किं नित्यं क्रीडा जीविकयोः अष्टाध्याय्यम्। ततः परं कानिचन ततः पूर्वं कानिचन सूत्राणि पठितानि त्रिलकाभ्यां कर्तरि कर्मणि च अधिकरणवाचिना च पूर्णगुणसहितार्थ निर्धारणे याजकादिभिश्च एतानि सर्वाणि पठितानि। षष्ठी ईषदकृता नै कालाः परिमाणिना प्राप्तापन्ने द्वितीयया। ततः पूर्वम् एतद् द्वितीय तृतीय चतुर्थतुर्याण्यन्य ततः पूर्वम् अर्धन्नपुंसकम् ततः पूर्वम् पूर्वापराधरोत्तरम् इत्यादि तृतीयपादादारभ्य इतः पूर्वम् सर्वाण्यपि सप्तदशसूत्राणि पठितानि सन्ति अस्माभिः। अष्टादशमिदं सूत्रम् कुगतिप्रादयः। यतः अष्टाध्यायी बुद्धिः अपि अवश्यं कर्तव्या। तदा कुत्र स्मः क्व स्मः इति अस्माकं ज्ञानं भवति। अन्यथा कौमुद्याम् अष्टाध्यायिक्रमः नास्ति खलु। अतः किञ्चित् भ्रमः भवितुम् अर्हति। अष्टाध्यायिक्रमः बुद्धौ अस्ति, वयं क्व स्मः अष्टाध्याय्याम्, तर्हि स्पष्टता जायते। अस्तु। सूत्रार्थः उक्तः एते समर्थेन नित्यं समस्यन्ते। एते के कु इति गतिसंज्ञकाः सन्ति ये ते अपि च प्रादयः ते समर्थेन समस्यन्ते नित्यं समस्यन्ते। सः तत्पुरुषः भवति इत्यपि ज्ञेयम्। तत्पुरुषसमासः तत्र भवति इत्यर्थः। कुत्सितः पुरुषः इति उदाहरणं दीयते। कु इत्यस्य उदाहरणं दीयते। कुत्सितः पुरुष इति नित्यमित्यनुवर्तते खलु। नित्यसमासः भविष्यति खलु। अतः नित्यसमासत्वात् अश्वपदविग्रहः इत्युच्यते। कः? अयमेव कुत्सितः पुरुषः इति अश्वपदविग्रहः वर्तते। यतः प्रकृते समस्तपदस्य स्वपदं नास्ति, किं कु इति नास्ति, तत्र कुत्सित इति अस्ति। कुत्सितार्थकस्य कु इति अव्ययस्यैवात्र ग्रहणम्। कुपुरुष इत्यादौ अथवा अत्र कुगतिप्रादयः इत्यत्र कु इति कुत्सितार्थपरकम् अव्ययं गृह्यते, न तु पृथ्वीपर्यायस्य। पृथ्वीपर्यायोऽपि एकः शब्दः अस्ति कुः कुः, अतः एव कुजः इति कथ्यते खलु। कुतः जायते यः सः कुजः। कः? मङ्गलो वा बुधो वा? भौमः एव मङ्गलः एव। अतः पृथ्वीपर्यायः कु तु अत्र नास्ति। एषः कु भिन्नः। कः कुः एषः चेत् अव्ययरूपः। अव्ययरूपं कु इति अस्ति। कथं तथा उच्यते इति चेत् गतिसाहचर्यातु गत्यादिसाहचर्यातु इति।
नाम गत्यादीनां साहचर्यमस्ति अतः। तत्र उच्यते खलु अद्रव्य निपातानां विषये उच्यते आदौ। निपाताः न न निपातानां न अस्ति खलु चादयो सत्त्वे इति तत्र आदौ उच्यते अद्रव्यार्थाः चादयः निपातसंज्ञकाः भवन्ति इति किमपि किल। अद्रव्यार्थाः चादे प्रादयः प्रादयस्तथा प्रादयस्तथा ओम् यथा प्रादीनामपि एतद् भवति खलु गतिसंज्ञा निपातसंज्ञा च। तर्हि अत्र गतिग्रहणं तर्हि गतिसंज्ञकानामपि निपातसंज्ञा भवति वा? यदि गतिसंज्ञकानामपि निपातसंज्ञा भवति तर्हि तेऽपि अव्ययरूपाः एव अव्ययभूताः एव किल। एकक्षणं कः क्रमः कः अस्ति? वर्जिन्न भवति यतोहि प्रादयः गति तत्र एकक्षणं तत्र संज्ञाप्रकरणे पठितं खलु इदम्। आम् तत्र एवमेव आसीत् प्रादयः अनन्तरं गतिश्च उपसर्गः क्रियायोगे न चादयो सत्त्वे सप्तपञ्चाशन् सूत्रम् अद्रव्यार्थाश्चादयः निपातसंज्ञाः स्युः प्रादयः अद्रव्यार्थाः प्रादयस्तथा। समीचीनं। प्रादयः अपि अद्रव्यार्थाः कीदृशाः भवन्ति? निपातसंज्ञकाः। 58 सूत्रम् 59 सूत्रे उपसर्गाः क्रियायोगे इत्युच्यते। ते उपसर्गाः क्रियायोगे न क्रियायोगे एते प्रादयः उपसर्गाः भवन्ति उपसर्गसंज्ञां भजन्ते। प्रादयः क्रियायोगे उपसर्गसंज्ञाः गतिसंज्ञाः च स्युः इति। सत्यं प्रादिनां गतिसंज्ञा अपि अस्ति एव खलु। अपि च तेषां निपातत्वम् अपि अस्ति एव निपातानां च अव्ययत्वम् अपि अस्ति एव। अतः गतिसंज्ञकाः केचन अव्ययरूपाः अपि भवन्ति। प्रादयः अपि अव्ययरूपाः अपि भवन्ति। अतः गतिसंज्ञकाः प्रादयश्च अव्ययरूपाः भवन्ति इति कृत्वा तत्साहचर्यात् मम उद्देश्यमस्ति अत्र पङ्क्तेः समन्वयेन किम् उक्तं गत्यादिसाहचर्यात् नाम गत्यादिसाहचर्यात् गतिसंज्ञकाः अपि अव्ययरूपाः भवन्ति प्रादयः अपि निपातत्वात् अव्ययरूपाः भवन्ति इति कृत्वा तत्साहचर्यात् नाम तस्य अत्र सह साहचर्यं वर्तते नाम सामीप्यं वर्तते कृत्वा अयं कु अपि अव्ययसंज्ञकः एव अत्र ग्राह्यः। अव्ययभिन्नः कुः अत्र न ग्राह्यः इत्यर्थः खलु। अपि च सत्यं गतिश्च गतिसंज्ञकाः सर्वेपि अव्ययसंज्ञकाः सर्वेपि निपातसंज्ञां भजन्ते एव खलु। प्राग् निपाताः ततः पूर्वमेव एते गतिसंज्ञकविधायकानि अपि सूत्राणि पठितानि खलु। अतः तेषाम् अव्ययत्वम् अस्ति एव। अतः कुतः निपातत्वात् कुतः स्वरादिनिपातमव्ययम् इति वचनात् स्वरादिगणे पठिताः निपाताश्च अव्ययसंज्ञां भजन्ते तर्हि एतेषाम् अव्ययसंज्ञा प्रकृते अस्ति एव। अतः अव्ययद्वयस्य साहचर्यात् अव्ययद्वयं किम् अस्ति सूत्रे गतिसंज्ञकाः एकः अव्ययसंज्ञां भजते प्रादयः अपि अव्ययसंज्ञां भजन्ते कुतः निपातत्वात् कुतः प्रकृते कु इत्यपि अव्ययमेव ग्राह्यम् कु इति अव्ययभिन्नं न ग्राह्यम् कुतः साहचर्यात् एवं खलु। अस्य साहचर्यं निपाते अव्यये तत्र एवमेव कु इति तु निपातत्वात् अव्ययत्वं भजते इति न स्यात्। कु इति तु पृथगेव अव्ययं किल। पृथगेव स्वरादौ पाठः वा अन्यत्र वा पाठः द्रष्टव्यः। स्वरादौ भवितुम् अर्हति द्रष्टव्यः। यथात्र न सूत्रे गतिग्रहणमस्ति कुगतिप्रादय तर्हि
तर्हि किम् ये प्रादयः भवन्ति तेषां गतिसंज्ञा तु अस्ति भवत्येव। एव। तर्हि गतिसंज्ञा गति इति किमर्थं वक्तव्यम् आम्, चेत् प्रादीनामेव गतिसंज्ञा नास्ति खलु। अन्येषामपि। अग्रे पश्यतु ऊर्यादिचुडाचश्च अनुप्रणञ्चान् इति परम् आदरानादरयोः अग्रे सदसति अग्रे त्रयमस्ति। भूषणेलम् अन्तरपरिग्रहे इतः परं सर्व गतिप्रपञ्चः एव पठनीयः अस्ति अस्माभिः। आमामाम् अग्रे अपि अस्ति। प्रादिनामेव गतिसंज्ञा इति नास्ति। प्रादिभिन्नानाम् अन्येषां बहूनां तत्र गतिसंज्ञा वर्तते। ओम् अतः गतिग्रहणं ज्ञायते। आमाम् कुत्सितः पुरुषः कुपुरुषः। तर्हि अस्वपदविग्रहः एषः। स्वपदविग्रहस्तु कुपुरुषसु इति अथवा पुरुषसु कु इति। अतः कुगतिप्रादयः इति प्रथमान्तत्वं प्रथमानिर्दिष्टत्वात् कु इत्यस्यैव पूर्वनिपातः कुपुरुषः इति सिद्ध्यति। ओम् एवं किल। आमाम् इदानीम् एतावानेव विषयः एतावानेव अत्र विषयः वर्तते। अग्रे कथयति मूले किं कथयति गतिश्च इत्यनुवर्तमाने पुनः तत्र प्रविष्टः इदानीं गतिसंज्ञा प्रकरणे प्रवेष्टव्यमस्ति। अतः कु इत्यस्य सम्बन्धः कुत्र वर्तते कुगतिप्रादयः इत्यत्र वर्तते। तत्र क्रमशः उदाहरणानि द्रष्टव्यानि सन्ति खलु। तत्र प्रथमम् उदाहरणं कु इत्यस्य दृष्टम्। इदानीं गति इत्यस्य उदाहरणानि द्रष्टव्यानि। समग्रोऽपि गतिप्रपञ्चः अत्र निरूपयिष्यते। नाम गतिसंज्ञकानादाय तत्पुरुषसमासः वक्ष्यते इत्यर्थः। अतः गतिप्रकरणं क्व अस्ति अष्टाध्याय्यां तद् स्मारयति किं पश्यतु। गतिश्च इत्यनुवर्तमाने इति क्रियायोगे इति चेति बोध्यम्। क्रियायोगे इत्यपि अनुवर्तते। तत्र अष्टाध्याय्यां प्रथमाध्यायस्य चतुर्थपादस्य नवपञ्चाशं सूत्रं किम् गतिश्च तच्च ततः गतिसंज्ञा प्रकरणम् आरभ्यते। कुतः नवपञ्चाशत् सूत्रादारभ्य अष्टसप्ततं सूत्रं यावत् नयते। अष्टसप्ततं सूत्रं किम् चेत् प्राध्वं बन्धने जीविकोपनिषदावौपम्ये इति अस्ति। तर्हि कति सूत्राणि इमानि पश्यतु। ऊर्याच्युडाचश्च प्रथमं किं गतिश्च ऊर्याच्युडाचश्च अनुप्रणञ्चानिति परम् आदरानादरयोः सदसति भूषणेलम् अन्तरपरिग्रहे कणे मनसि श्रद्धा प्रतीघाते पुरोव्ययम् अस्तञ्च अच्छगत्यर्थवदेषु अदोनुपदेशे तिरोऽन्तर्धौ विभाषा क्वञ् उपादेन्वादे साक्षात् प्रभृतीनि च अनत्याधान वृषि मनसि मध्ये पदे निवचने च नित्यं हस्ते बाणामुपयमने प्राध्वं बन्धने जीविकोपनिषदावौपम्ये इति। एवम् इमानि गतिसंज्ञा विधायकम्। तत्र नाम तत्र सर्वत्रापि अग्रे गतिः इति अनुवर्तते इति कथयति। नाम इत्यनुवर्तमाने अपि च तत्र व्याख्यात्र उच्यते। किमुच्यते क्रियायोगे इत्येति बोध्यम् उपसर्गाः प्रादयः उपसर्गाः क्रियायोगे ततः क्रियायोगे इत्यपि आयाति इत्यर्थः। एवं किल। तर्हि पश्यतु इदं गतिसंज्ञा प्रकरणं निपातसंज्ञान्तर्गतं वर्तते। निपातसंज्ञायाः अवान्तरप्रकरणं वर्तते। नाम इमे अपि निपातसंज्ञां भजन्ते के गतिसंज्ञकाः अथवा केचन निपाताः गतिसंज्ञामपि भजन्ते। कथञ्चिद् वा वदेम विषयः समानः। अतः निपातत्वात् येषाम् अव्ययत्वम् अतः गतिसंज्ञकानां सर्वेषामपि अव्ययत्वं भवत्येव। कुतः निपातत्वात्
निपातत्वात् कुतः निपा स्वरादिनिपातमव्ययम् इति शास्त्रानुशासनात् इति शास्त्रात् ज्ञायते। आमाम् तत्र इदानीं क्रमशः गतिसंज्ञकान् परिचाय्य कुगतिप्रादयः इत्यस्य द्वितीय गति इति सम्बद्धानाम् उदाहरणानि इदानीं सूत्राणि प्रदास्यन्ते। तत्र आद्यं गतिसंज्ञकम् उदाहरणं सूत्रम् ऊर्यादिच्युडाचश्च ऊर्यादिच्युडाचश्च इति सूत्रे द्वे पदे स्तः ऊर्यादिच्युडाचः इति एकम् च इति अपरं पदम्। तत्र ऊरी आदिः येषान्ते ऊर्यादयः गणः आगतः। गणः आगतश्चेत् तत् द्रष्टव्यः, एकवारं निश्चयेन पठनीयः। तर्हि क्षणमेकं गणपाठं पश्यामि। पुस्तकालयः व्याकरणं गणपाठः 1461 नासिकां प्रक्षालयत्। वस्त्रेण सम्यक्तया एतत् करोतु, भवतः कफः वारितः स्यात्। शैत्यम् अस्ति खलु इतोपि हिमाचले? अत्र अस्ति सम्यक् नाम अधिकं तु नास्ति। अवतरच्छैत्यम् गच्छच्छैत्यम् अस्ति। अस्तु, ऊर्यादिगणः अस्ति भोः। ऊरी, उररी, तन्धी, ताली, आताली, वेताली, धूली, धूसी, शकला, संशकला, धुंसकला, भ्रंसकला, गुलुगुधा, सजूस्। कश्चन शब्दः श्रूयते। गुलुगुधा अधुना सम्यक् अस्ति। गुलुगुधा, सजूस्, फल, फली, विक्ली, आक्ली, आलोष्ठी, केवाली, केवासी, सेवासी, पर्याली, शेवाली, वर्षाली, अच्यूमषा, वश्मषा, मस्मसा, मसमसा। अतीव रुचिकराः शब्दाः। इंटरेस्टेड बर्ड्स आर देयर। औषट, श्रौषट, वौषट, वषट, स्वाहा, स्वधा, बन्धा, प्रादुस्, अतु, आविस् इत्यूर्यादयः। एते शब्दाः ऊर्यादिगणे पठिताः सन्ति। उरी येषान्ते ऊर्यादयः। ऊर्यादयश्च स्विश्च, स्वी इति प्रत्ययः अस्ति। सम्पद्यकर्तरि कृभस्ति योगे सम्पद्यकर्तरि च्विः इत्यनेन विधीयते खलु। सः च्वि यत्र गृह्यते। ऊर्यादयश्च स्विश्च डाच् च इति ऊर्यादिचुडाचः। बहुव्रीहि गर्भ इतरेतर योगद्वन्द्वः भवति। बहुव्रीहि कुत्र? ऊर्यादि इत्यत्र। गतिः इति अनुवर्तते, क्रिया योगे इत्यनुवर्तते, निपाताः इत्यपि अनुवर्तते। कथयति अग्रे किं अनुवर्तयामः। कथयति, किं कथयति व्याख्याता? उरी इति अव्ययम् अङ्गीकारे, अङ्गीकारार्थे उरी इति अव्ययम् उपयुज्यते। तस्य
उरी कृत्वा इत्यनेन समासः इत्यस्य खलु अग्रे कृत्वा इत्यनेन गतिसमासः नित्यतया समासः भवति उरी उरीकृत्य पृथक् कृत्वा पृथक् इति वक्तुं न शक्यते कुतः नित्यं क्रीडा जीविकयोः इत्यतः नित्यम् इत्यनुवर्तमाने अथ उरी इति अव्ययपूर्वकात् कृ इति धातोः त्वा इति प्रत्ययः केन मानकर्तृकयोः पूर्वकाले इति पठिष्यते क्वा कृदन्तेषु कृत्सु पठिष्यते का स्थितिः जाता ऊरी कृ त्वा ह्रस्वस्य विधिकृति तुक् इत्यनेन तुगागमः उरी कृ न न न तुक् तु पश्चात् भविष्यति ल्यपादौ ल्यप् आदौ भविष्यति समासेन पूर्वेक्तो लिपु इत्यनेन त्वः ल्यबादेशः ऊरी अधुना पित्परकत्वं लब्धम् पित्परकत्वे सत्येव पित् यदा परे भवति तदैव तत्र तुक् अथ उरीकृतु या उरीकृत्य कुगतिप्रादयः इत्यनेन गतित्वात् समासः उरीकृत्य ऊरीकृत्य इति सिद्ध्यति एवं किल ओम् इति तत्र ऊर्यादिगणस्थस्य एकस्य उदाहरणं दत्तं एवं तत्र अन्यानि अपि द्रष्टुं शक्नुमः उरीकृत्य तन्थीकृत्य तालीकृत्य किमपि ये तत्र शब्दाः वर्तन्ते इदानीम् ऊर्यादिचुडाचश्च इत्यत्र विषयत्रयम् उक्तम् छि इत्यस्यापि गतिसंज्ञा भवति खलु कदा क्रियायोगे गतिसंज्ञाः स्युः नाम च्विति प्रत्ययान्तस्य इत्यर्थः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति खलु सूत्रार्थः ऊर्यादयः ये सन्ति च्यन्ताः ये सन्ति डाजन्ताश्च ये सन्ति तेषां गतिसंज्ञा भवति इति अवगन्तव्यः कस्य अर्थः ऊर्याचुडाचश्च इत्यस्य व्याख्यात्राप्युक्तं खलु पश्यतु उपरि चुडाचौ प्रत्ययौ स्तः तद् मया पूर्वं त्यक्तमभूत् परन्तु सामान्यः विषयः अवगन्तुं शक्यते अस्तु तर्हि च्वि प्रत्ययान्तस्य उदाहरणं कथयति किं शुक्लीकृत्य इति तत्र अभूततद्भावे एव च्वि भवति इति अस्माकं पूर्वमपि चर्चाः जाताः सन्ति बहुधा केन कृभ्वस्ति योगे सम्पद्यकर्तरि च्विः इति अभूतभावे च्विः अतः विग्रहः कथम् अशुक्लं शुक्लं कृत्वा इति विग्रहः अश्वपदविग्रहः ततः शुक्ल च्वि कृ त्वा गतिसमासे सति को लिप् गतिसमासः क्रियते केन आदौ केन भूतिप्रादयः इत्यनेन तर्हि का स्थितिः जाता शुक्ल कृत्य शुक्ल स्वीकृत्य च्वि इत्यत्र चकारस्य इति संज्ञा इकारस्य इति संज्ञा वेरपृक्तस्य इति वलोपः कथयति वेरपृक्तस्य इत्यनेन वकारस्यापि लोपः सर्वं समाप्तं किमपि न अवशिष्टम् तर्हि का स्थितिः शुक्ल कृत्य इत्यवस्थायाम् अस्य चौ इति सूत्रं यदस्ति तेन सूत्रेण शुक्ल इत्यत्र लकारोत्तरवर्ति अकारः यः तस्य ई इति भवति शुक्लीकृत्य इति सिद्ध्यति किल अतः किं भवति शुक्लीकृत्य इति भवति इति उदाहरणं सिद्ध्यति इत्यर्थः एवञ्च ऊर्यादिचुडाचश्च इत्यत्र ऊर्यादिनाङ्गतित्वात् तत्पुरुषसमासस्य उदाहरणं दृष्टम् च्विप्रत्ययान्तत्वात् च्विप्रत्ययान्तस्य गतित्वात् तत्पुरुषस्य उदाहरणं दृष्टं शुक्लीकृत्य इति
अन्तिमः प्रत्ययः सूत्रे पठितः डाच्। डाच् प्रत्ययान्तत्वात् गतित्वस्य उदाहरणम् अधुना प्रकृते अवलोकयिष्यते। एवं किल उदाहरणमस्ति पटपटाकृत्य खलु। तत्र कथयति पटपटा इति शब्दं कृत्वा इत्यर्थः कस्य पटपटाकृत्य इत्यस्य अव्यक्तानुकरणाद्व्यवहारार्थादनितौडाचु इति पटच्छब्दात् डाचि द्वित्वम्। इदं सूत्रम् अस्माकं कृते नूतनं नास्ति। सन्धिप्रकरणे पठेति इत्यादि साधनसमये पठितम्। पटच्छब्दात् डाच् प्रत्ययः विधीयते। पठतु डाच् डाचि बहुलं द्वे भवतः इत्यनेन एवमेव वार्तिकेन डाच् तु एतेन सूत्रेण विहितः केन अव्यक्तानुकरणात् इत्यनेन। वार्तिकेन द्वित्वं तदपि वार्तिकं सन्धिप्रकरणे अपाठि। अतः का स्थितिः? पठतु पठतु कृत्य कृतत्वा इत्यादि। आदौ समासस्तु अनन्तरम् आदौ पटपट इति डाजन्तं खलु साधनीयम्। द्वित्वं टिलोपः टिलोपः केन? टिलोपः तेन खलु टेः इत्यनेन वा? यतः डाच् इति डाच् प्रगत्वम् अस्ति इति मम भाति। एकक्षणं पश्यामः। एतेनपि शार्ट्कट् एव कृतम्। अन्यः व्याख्याता कदाचित् साहाय्यं कुर्यात्। पटत् पटत् आ इति अस्ति खलु स्थितिः। तत्र टिलोपः केन? टेः इत्यनेन षष्ठाध्यायस्य चतुर्थपादस्य 43-उत्तरशततमं सूत्रम्। धन्यवादः गोपालदत्तपाण्डेवर्याय। अस्तु, अस्माभिः स एव उक्तः, परन्तु सञ्चयः किञ्चित् आसीत्। अस्तु, तर्हि का स्थितिः जाता? पठतु पटु आ पठतु पटा इति जातम् इति स्थितिः जाता खलु। ततः भोः पटत् पटत् इति स्थितिः खलु। द्वित्वं वार्तिकेन द्वित्वं विहितं डाचि परे। का स्थितिः जाता? पठतु पठतु आ इति स्थितिः जाता खलु। डाचः आ खलु अवशिष्टः। पठतु पठतु आ इत्यवस्थायाम् तत्र टिलोपः। का स्थितिः? पठतु पटु पठत द्वितीयस्य टेः एव लोपः भविष्यति खलु। पठत पट आ। यतः प्रथमात् तु परे डाच् नास्ति, द्वितीयात् पठतः एव परे डाच् अस्ति। अतः द्वितीयस्य पठत् इत्यस्य टिलोपः भविष्यति। पठतु पटु आ पठतु पटा इति आयातम् एतावता। पठतु पटा इत्यवस्थायां तत्र एकं वार्तिकं तद्धितेषु पठिष्यते स्वार्थिकप्रकरणे इत्यत्रैव। क्व अव्यक्तानुकरणात् इति सूत्रपठनसमये एव तद्धितेषु पठिष्यते। किम्? नित्यमां रेडिते डाचीति वक्तव्यम्। तदत्र स्मारितमपि एतेन।
व्याख्यात्र नित्यमाम् रेडिते डाचि इति वक्तव्यम् इति किं कथयति इदं वार्तिकम् इति तकारपकारयोः पकार एकादेशः पकार एकादेशः तस्य अर्थः कः डाच् परं यदाम् रेडितम् नाम डाच् परे अस्ति यस्मात् तादृशम् आम्रेडितम् तस्मिन् परे पूर्वपरयोः वर्णयोः पररूपं स्यात् पररूपं तेन विधीयते तर्हि प्रकृते आम्रेडितं किं भवति तस्य परमाम्रेडितं तर्हि पठत् पठत् अनयोः द्वितीयं यत् पठत् यस्य टेः लोपः कृतः तस्य आम्रेडितसंज्ञा भवति तस्मिन् आम्रेडिते परतः यदा तद् आम्रेडितं तद् परे भवति तदा पूर्वपरयोः वर्णयोः पररूपं स्यात् तर्हि पूर्ववर्णः कः अस्ति पठत् इत्यस्य त इति वर्णः तकारः परवर्णः कः अस्ति पटा इत्यस्य प इति वर्णः तर्हि पूर्वस्य त परस्य प अनयोः उभयोः अपि स्थाने पररूपमेकादेशः भवति परे कः परे प इति अस्ति अतः तपयोः स्थाने नाम तकारपकारयोः स्थाने प इत्येव भवति तर्हि किम् आयातम् पटपटा इति आयातम् एषः परसवर्णः वक्तव्यः कः परसवर्णः एकादेशः यथा अस्माभिः पररूपम् इति कथयन् अस्मि खलु आम् पररूपः राचि विवक्षिते द्वे बहुलम् इत्यनेन पररूपं भवति तदग्रे पठिष्यते परन्तु अत्र एतेन शार्ट्कट् मध्ये सारल्याय उक्तं किम् तकारपकारयोः पकार एकादेशः पररूपमेकादेशः भवति अतः पटपटा इति आयातम् पटपटा कृत्वा इत्यादि सर्वं पटपटा इत्यस्य च डाजन्तत्वात् ऊर्यादिचुडाजश्च इत्यनेन सूत्रेण गतिसंज्ञा चेत् कुगतिप्रादयः इत्यनेन समासः पटपटा कृत्य इति रूपं सिद्ध्यति समासेनैक्तो लिप् समासे सति अत्र त्वः ल्यवादेशोऽपि भवति पटपटा कृत्य इति रूपं सिद्ध्यति इत्यर्थः स्पष्टं वा आम् स्पष्टम् स्पष्टं चेत् अग्रे वार्तिकं पठ्यते कारिका शब्दस्योपसङ्ख्यानम् इति कारिका शब्दस्य षष्ठ्यन्तम् उपसङ्ख्यानं प्रथमान्तम् कारिका इति शब्दस्य किं कथयति गतिसंज्ञायाः इति शेषः नाम गतिसंज्ञां कर्तुं गतिसंज्ञाया न प्रकृते ऊर्यादिगणे वा अथवा गतिसंज्ञाप्रसङ्गे इत्येव कथनी गतिसंज्ञायाः नाम कारिका शब्दस्यापि गतिसंज्ञायाः उपसङ्ख्यानं नाम वचनं कर्तव्यम् इति वार्तिकस्य अर्थः कारिका शब्दं व्याचष्टे नाम कारिका शब्दं व्याख्याति मूले किं कारिका क्रिया कारिका अर्थात् क्रिया स्त्रियां क्तिन् इत्यधिकारे धात्वर्थनिर्देशे धात्वर्थनिर्देशे प्रकृते णुल् कृतः वर्तते डुक्रियकरणे इति धातोः अर्थः ततः णुल् तस्य धातोः अर्थनिर्देशे एव कृतः वर्तते धातोः यः अर्थः तस्मिन्नेव अर्थे तत्र णुल् कृतः वर्तते इत्यर्थः खलु अतः कारिका क्रिया भवति इति अर्थः आयाति कारिका कृत्य नाम क्रियां कृत्वा इत्यर्थः खलु तर्हि वार्तिकेन कारिका इत्यस्य गतिसमासः गतिसमासत्वात् वार्तिकेन कारिका इत्यस्य गतिसंज्ञात्वात् समासः किं कथयति अग्रे द्वितीयान्तस्य गतिसमासे क्तो लिप् कारिका कृत्य कारिकां कृत्वा इति खलु विग्रहः क्रियते खलु
न कारिकां कृत्वा इति विग्रहः वा? इति विग्रहः कथं स्यात्? सत्यम्, इत्येव विग्रहः भवेत् खलु। कारिकां कृत्वा इति अश्वपदविग्रहः एव किल। क्रियां कृत्वा इति वक्तुं शक्नुमः न? तत्तु स तु अर्थः उच्यते। कारिकां कृत्वा इत्येव लौकिकविग्रहः कर्तव्यः। सत्यं सत्यं, सः अश्वपदविग्रहः एव अस्ति। कारिकां कृत्वा कुतः कुतः? यतः पदं किम् अस्ति, पदं किं साधनीयं, पदं तु कारिका कृत्य इति साधनीयं। कृत्य साधनीयं कृत्वा लौकिके विग्रहे तु कृत्य इति न श्रूयते खलु। अत एव अश्वपदविग्रहः, यतोहि नित्यसमासः खलु, नित्यम् इति अनुवृत्तेः। परन्तु नित्यमिति अनुवृत्तिस्तु समासविषये, सत्यं समासविषये भवति। समासः एव खलु क्रियमाणः वर्तते। गतिसंज्ञाविषये नित्यमिति नानुवर्तते, यतः गतिसंज्ञा तु भिन्नस्थले वर्तते, समासस्थलं भिन्नं वर्तते अष्टाध्याय्याम्। अस्तु भवतु। स्त्रियाङ्नित्यधिकारे धातु अस्तु इति पठितम्। द्वितीयान्तस्य गतिसमासे को लिप् सुब्लुक् कारिकाशब्दः अत्र न कर्तृवाची, कर्तृवाची नास्ति। कर्तरि अपि खलु उणुल् भवति। तेन स्त्रियाम् अणुल् त्रिचौ इत्यनेन अणुलि स्त्रियां कारिका इति यत् सिद्ध्यति तस्य कर्त्री इति अर्थः खलु स्यात्। पुनः प्रकृते कर्तृवाची नास्ति। कुतः? न च श्लोकवाची कारिका, यथा साङ्ख्यकारिकाः। साङ्ख्यकारिका इति ग्रन्थे विद्यमानाः श्लोकाः इत्यर्थः। श्लोकाय अपि कारिका इति व्यवहारः अस्ति खलु। सोऽपि नास्ति अत्र। कुतः? व्याख्यानात्। व्याख्यानात् नाम व्याख्यानं कुतः? प्रयोगं दृष्ट्वा। नाम श्लोकार्थे कारिका शब्दः गतिसंज्ञकः न व्यवहृतः दृश्यते। कर्त्र्यर्थे कारिका शब्दः गतिसंज्ञकः न व्यवहृतः दृश्यते इत्येव व्याख्यानम्, अन्यत् किमपि न। प्रयुक्तानां चैदमन्वाख्यानम्। अतः श्लोकवाचकः नास्ति, कर्तृवाचकः नास्ति, अपि तु क्रियावाचकः तावदेव। अतः कारिका कृत्या इति सिद्ध्यति इत्यर्थः। कर्तरि अणुवल् भवति अनन्तरं तर्हि अत्र यः अणुवल् कृतः सः क्रिया सः धात्वर्थनिर्देशे उक्तं खलु। स्त्रियां तिन् इत्यधिकारे धात्वर्थनिर्देशेण पठिष्यते। पठिष्यते पूर्वमपि प्रचर्चितम् अस्ति अस्माभिः, परन्तु सद्यः कौमुद्यान्तर्नायातमिति कदाचित् भवतः बुद्धौ तद्दृढं न स्यात्। अधुना मूले तु आगमिष्यति, अग्रे कृत्सु पठिष्यते। एवं किल? ज्ञायते किल? एवं तर्हि ऊर्याच्चुडाचश्चेति सूत्रस्थः विषयः समाप्तिं गतः। कुगतिप्रादयः इत्यस्य विषयस्तु समाप्तिं न गतः। तत्र तु इदानीं गतिसंज्ञकं समग्रम् अपि प्रकरणं प्रपञ्च्य ततः परं प्रादिसमासं प्रति प्रवेक्ष्यति ग्रन्थकारः। सद्यः गतिसंज्ञकप्रकरणमादाय तत्पुरुष व्याख्यानं प्रचरति, तत्पुरुषान्वाख्यानं प्रचरति। एवं किल? तर्हि अग्रे गच्छामः। अग्रिममेव सूत्रं साक्षात् क्रमेणैव गम्स्यते अधुना ग्रन्थकारेण। सूत्रमस्ति अनुकरणं चानिति परम्। अनुकरणं चानिति परम्। अनुकरणं चानिति परम् इति अस्ति। अनुकरणं प्रथमा विभक्तेः एकवचनं च अव्ययपदम्। इतिः परः यस्मात् तत् इति परम्। न इति परम् अनिति परम् खलु। इति अव्ययं किञ्चन। गतिः क्रियायोगे निपाताः इत्यादयः आयान्ति न अनुवर्तन्ते। उदाहरणं साक्षात् उदाहरणे एव प्रविशति। सूत्रार्थस्तु अमुना उक्तः
केन व्याख्यातरा किमुक्तम् अनुकरणं गतिशून्यं स्यात् इति परं वर्जयित्वा इत्यर्थः अनुकरणं गतिशून्यकं भवति। अनितिपरम् इत्येव अतः उक्तम्। अनुकरणं गतिसंज्ञं नाम तद् अनुकरणं यद् वर्तते तस्मात् अनुकरणात् परे इति शब्दः न स्यात्। अनुकरणं नाम कस्यचित् शब्दस्य अनुकरणं। यथा धडाम् इति किमपि वृक्षः पतति, शब्दः जायते धडाम्, तदा वयं वदामः धडाम् जातम्। अथवा पटत् इति कश्चन शब्दः जायते, वयं वदामः पटत् इति शब्दः जातः। तर्हि अस्माभिः तस्य शब्दस्य अनुकरणं यत् क्रियते सः शब्दः तस्मिन् विषये अपि सन्धिप्रकरणे पठितं वर्तते। सः अनुकरणशब्दः पठितमासीत्। अनुकरणं गतिशून्यं स्यात् इति परं वर्जयित्वा कदा यदि तस्मात् परे इति नास्ति, इति अव्ययं नास्ति, इति अव्ययं नास्ति तदैव नान्यथा। किमुदाहरणं? खाट् कृत्य केचन ष्ठीवनसमये कुर्वन्ति खलु, कफे तेषां कण्ठे कश्चन दोषो जायते अथवा कफः यदा बहिः कण्ठदेशात् मुखदेशं समवाप्य बहिः निर्गन्तुम् उद्युक्तः भवति, तदा ष्ठीवनं कुर्वन्ति जनाः। तदा किं कुर्वन्ति खलु, खाट् इति किमपि तथा ष्ठीवनसमये कुर्वन्ति खलु, तत् खाट् इति शब्दं कृत्वा इत्यर्थः। खाट् कृत्य, खाट् इति शब्दं कृत्वा अथवा खाट् कृत्वा इति विग्रहः कर्तव्यः। खाट् कृत्वा इति अश्वपदविग्रहे इति शब्दः परे नास्ति, इति नास्ति, अतः समासः इति कृत्वा तस्य गतिसंज्ञा केन अनुकरणं जानिति परम् इत्यनेन गतिसंज्ञत्वात् भूतिप्रादेः समासः। गतिसमासे क्तोल्यप् समासेन पूर्वे क्तोल्यप् इत्यनेन ल्यप्। खाट् कृत्य वृद्धः खाट् कृत्य उपविशति, रोगी खाट् कृत्य कासते। एवं रीत्या उदाहरणेषु प्रयोगः कर्तुं शक्यते। खाडिति कृता अनितिपरम् इति किम्? अनितिपरं किं नाम अनितिपरम् इति नोच्येत यदि, तर्हि यत्र इति परे अस्ति तत्रापि गतिसंज्ञत्वात् समासः स्यात्, परन्तु तत्र समासः नापेक्षितः। मूले उक्तं किं? खाडिति कृत्वा निरष्ठीवत्। ष्ठिवु धातुः अस्ति खलु, ष्ठिवु निरष्ठीवत् नाम अष्ठीवत्, निरष्ठीवत् नाम ष्ठीवनं कृतवान् इत्यर्थः। थूका इति कथयति। न चात्र इति शब्देन व्यवहितत्वे क्रियायोगाभावादेव गतिसंज्ञा न भविष्य। अग्रे भिन्नः विषयः। खाट् कृत्वा नाम खाड् इति कृत्वा प्रकृते इति शब्दः परे अस्ति, अतः कृत्वा खाट् इत्यस्य गतिसंज्ञा न भवति। केन? अनुकरणं चानिति परम् इत्यनेन। एवं खलु? अतः समासोऽपि न भवति, अन्यथा खाड् इति कृत्य इति भवति स्म अनिष्टप्रयोगः। एवं खलु? एतावान् विषयः अवगतः? प्रत्युदाहरणं यावत् विषयः अवगतः? यत्र परं शब्दं यदि नापि भवति तर्हि कुत्र परम् इति यदि नापि भवति तर्हि अपि भवितुमर्हति। एवं कथं भवितुमर्हति? अनीतौ इति प्रयोगे अनीतौ अनुकरणं च अनीतौ जानीतौ च अनीतौ इति। अनीतौ इति पदे इति अव्ययं नास्ति खलु, तर्हि कथम् अनीतौ इति वक्तव्यम्? इति अव्ययम् अस्ति खलु, तर्हि अनीतौ इति कथं वक्तव्यम्? अव्ययं तु सदृशं त्रिषु लिङ्गेषु इति भवति। आमां, तर्हि एतावदेव अनीति। तत्र अग्रेपि भवता जिज्ञासा उत्थापयितुं शक्यते। इति इत्यस्य किमस्ति तद्? समासः अपि अस्ति इति परम्। अरे नैव,
भवता उच्यते खलु परम् इति नास्ति अनितौ इत्येव वक्तुं शक्यते। आमाम्। मया उक्तं किम् उक्तम् अनितौ इति कथम् अनितौ इति तु इति अव्ययं न भवति। आमाम्। हम्म? अव्ययस्य तु त्रिसु परन्तु तद् प्रकृतिवदनुकरणम् इत्यादि किमपि उक्त्वा तस्य निर्देशाय अव्ययत्वं गृहीतुं शक्यते खलु। तेन भवितुम् इति चेत् अर्हति। प्रकृतिवदनुकरणम् इत्यादि दीर्घाध्याहारे अध्याहारे परम् इति ग्रहणे च समानः एव विषयः खलु। अथ गौरवदोषादिकम् अस्ति इति न चिन्तनीयम्। अस्तु भवतु। अपि च मुनिः स्वतन्त्रः तावदेव समाप्तम्। अग्रे किं कथयति न च अत्र इति शब्देन व्यवहितत्वे क्व खाट् इति कृत्वा हरि ओम् हरि ओम् हरि ओम् खाट् इति कृत्वा इत्यत्र इति शब्देन व्यवधानं भवति खलु। क्रियायोगाभावादेव गतिसंज्ञा न भविष्यति। भोः भोः खाट् इति कृत्वा नाम गतिसंज्ञा नाम प्रकृतसूत्रेषु अग्रे अग्रे सर्वत्र क्रियायोगे इत्यपि खलु अनुवर्तते। अतः क्रियायोगे प्रकृते इति शब्दव्यवधानेन खाट् इत्यस्य कृत्वा इति क्रियया योगः न भविष्यति। कुतः इति व्यवधानात्। तत् किम् अनितिग्रहणेन इति वाच्यं तर्हि अनितिग्रहणं व्यर्थं स्वयमेव अत्र गतिसंज्ञा न प्राप्नोति। अतः अनितिग्रहणं कुतः उच्यते किम् यथा कथञ्चित् क्रियायोगसत्त्वात् नाम प्रकृते इति इत्यस्य मध्ये व्यवधानम् अस्ति चेदपि यथा कथञ्चित् क्रियया तु योगः खाट् इत्यस्य अस्ति एव। अन्वयवशात् वा परम्पराया वा कथञ्चित् क्रियया योगः अस्ति एव। खाट् इति कृत्वा क्रिया योगः तु अस्ति एव। ते प्राग्धातोः इति सूत्रं तु ते के गत्युपसर्गसंज्ञाः धातोः प्रागुपयुज्यन्ते। तर्हि प्रकृते अपि कृत्वा इत्यत्र कृ इति धातुः अस्ति तस्मात् पूर्वमेव खाट् इति यदि भवति तदा एव गतिसंज्ञा अन्यथा न। यतोहि इति व्यवधानम् अस्ति खलु। अतः इति सूत्रं तु गत्युपसर्गाः धातोः प्रागेव प्रयोज्याः न तु परतः इति प्रयोगनियमपरमेव इति भावः। नाम ते धातोः पूर्वमेव प्रयोज्याः न तु परे इति प्रयोगनियमपरम् एव। नाम इति प्रयोगः नाम इति न तु परतः नाम इति नियमं कथयितुमेव वर्तते न परतः इति प्रयोगनियमपरम् एव। प्रकृते तु क्रियया योगः खलु प्रतिपादयितुम् इष्टः। सः तु प्रकृते वर्तते एव। अतः क्रियया योगः नास्ति इति न शङ्कनीयम्। क्रियया योगः अत्र कथञ्चित् वर्तते एव। तद् इति उक्त्वा तत्र शङ्क्यते। किं शङ्क्यते नाम इदमेव। तर्हि ते प्राग्धातोः इत्यस्य का गतिः इति उच्यते। नाम ते के गत्युपसर्गसंज्ञाः धातोः प्रागेव प्रयोज्याः न तु परतः इति तेन उच्यते। किल तर्हि नाम तस्य अयमर्थः आयाति नाम समासादौ